I am Priyanka Patel. 2026 board की एग्ज़ाम के लिए मोस्ट IMP 7 श्लोक। इसमें नंबर 1। संगच्छध्वं संवदध्वं संवो मनांसि जानताम् देवभागं यथा पूर्वे संजानाना उपासते। नेक्स्ट। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। नेक्स्ट। आपसुराम समरेषु भीमा, दानेषु कर्णस्य, नयेषु कृष्ण। भीष्म प्रतिज्ञा परिपालनेषु विक्रान्तकार्येषु भवाञ्जनेय। नेक्स्ट। विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते शत्रुमध्ये अरण्ये शरण्ये सदा मा प्रपाहि गतिस्त्वं गतिस्त्वं त्वमेका भवानि। नेक्स्ट। अनाथो दरिद्रो जरारोगयुक्तो महाक्षीणदीना सदा जाड्यवक्त्र विपत्तो प्रविष्ट प्रणष्ट सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानि। नेक्स्ट। जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्म मृतस्य च तस्मात् परिहार्यर्थे न त्वं शोचितुम् अर्हसि। नेक्स्ट। यस्मान्नो द्रिजते लोको लोकान्नो द्रिजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रिय।